श्री बुध अष्टोत्तर शतनामस्तोत्रम्। बुधो बुधार्चितः सौम्यः सौम्यचित्तः शुभप्रदः दृढव्रतो दृढबलश्रुतिजालप्रबोधकः सत्यवासः सत्यवचा श्रेयसां पतिरव्ययः सोमजः सुखदः श्रीमान् सोमवंशप्रदीपकः वेदविद्वेदतत्त्वज्ञो वेदान्तज्ञानभास्करः विद्याविचक्षणविदुर्विद्वत्प्रीतिकरो ऋजः विश्वानुकूलसञ्चारी विशेषविनयान्वितः विविधागमसारज्ञो वीर्यवान् विगतज्वरः त्रिवर्गफलदोऽनन्तः त्रिदशाधिपपूजितः बुद्धिमान् बहुशास्त्रज्ञो बली बन्धविमोचकः वक्रातिवक्रगमनो वासवो वसुधाधिपः प्रसादवदनो वन्द्यो वरेण्यो वाग्विलक्षणः सत्यवान् सत्यसङ्कल्पः सत्यबन्धिः सदादरः सर्वरोगप्रशमनः सर्वमृत्युनिवारकः वाणिज्यनिपुणो वश्यो वाताङ्गी वातरोगकृत् स्थूलस्थैर्यगुणाध्यक्षः स्थूलसूक्ष्मादिकारणः अप्रकाशप्रकाशात्मा गणो गगनभूषणः विधिस्तुत्यो विशालाक्षो विद्वज्जनमनोहरः चारुशीलस्वप्रकाशो चपलश्च जितेन्द्रियः उदग्मुखो मखासक्तो मगधाधिपतिर्हरः सौम्यवत्सरसञ्जातः सोमप्रियकरः सुखी सिंहादिरूढः सर्वज्ञः शिखिवर्णः शिवङ्करः पीताम्बरो पीतवपुः पीतचक्रध्वजाङ्कितः खड्गचर्मधरः कार्यकर्ता कलुषहारकः आत्रेयगोत्रज्योत्यन्तविनयो विश्वपावनः चाम्पेयपुष्पसङ्काशश्चारणचारुभूषणः वीतरागो वीतभयो विशुद्धकनकप्रभः बन्धुप्रियो बन्धयुक्तो वनमण्डलसंश्रितः अर्केशानप्रदेशस्थः तर्कशास्त्रविशारदः प्रशान्तप्रीतिसंयुक्तः प्रियकृत्प्रियभाषणः मेधावी माधवासक्तो मिथुनाधिपतिः सुधीः कन्याराशिप्रियः कामप्रदो गणपलाश्रयः बुधस्येवं प्रकारेण नाम्नामष्टोत्तरं शतं सम्पूज्य विधिवत्कर्ता सर्वान् कामानवाप्नुयात् इति बुधाष्टोत्तरशतनामस्तोत्रम्। बुध अष्टोत्तर शतनामावळि। ॐ बुधाय नमः। ॐ बुधार्चिताय नमः। ॐ सौम्याय नमः। ॐ सौम्यचित्ताय नमः। ॐ शुभप्रदाय नमः। ॐ दृढव्रताय नमः। ॐ दृढफलाय नमः। ॐ श्रुतिजालप्रबोधकाय नमः। ॐ सत्यवासाय नमः। ॐ सत्यवचसे नमः। ॐ श्रेयसां पतये नमः। ॐ अव्ययाय नमः। ॐ सोमजाय नमः। ॐ सुखदाय नमः। ॐ श्रीमते नमः। ॐ सोमवंशप्रदीपकाय नमः। ॐ वेदविदे नमः। ॐ वेदतत्त्वाशाय नमः। ॐ वेदान्तज्ञानभास्कराय नमः। ॐ विद्याविचक्षणाय नमः। ॐ विदुषे नमः। ॐ विद्वत्प्रीतिकराय नमः। ॐ ऋजवे नमः। ॐ विश्वानुकूलसञ्चाराय नमः। ॐ विशेषविनयान्विताय नमः। ॐ विविधागमसारज्ञाय नमः। ॐ वीर्यवते नमः। ॐ विगतज्वराय नमः। ॐ त्रिवर्गफलदाय नमः। ॐ अनन्ताय नमः। ॐ त्रिदशाधिपपूजिताय नमः। ॐ बुद्धिमते नमः। ॐ बहुशास्त्रज्ञाय नमः। ॐ बलिने नमः। ॐ बन्धविमोचकाय नमः। ॐ वक्रातिवक्रगमनाय नमः। ॐ वासवाय नमः। ॐ वसुधाधिपाय नमः। ॐ प्रसन्नवदनाय नमः। ॐ वन्द्याय नमः। ॐ वरेण्याय नमः। ॐ वाग्विलक्षणाय नमः। ॐ सत्यवते नमः। ॐ सत्यसङ्कल्पाय नमः। ॐ सत्यबन्धवे नमः। ॐ सदादराय नमः। ॐ सर्वरोगप्रशमनाय नमः। ॐ सर्वमृत्युनिवारकाय नमः। ॐ वाणिज्यनिपुणाय नमः। ॐ वश्याय नमः। ॐ वाताङ्गाय नमः। ॐ वातरोगहृते नमः। ॐ स्थूलाय नमः। ॐ स्थैर्यगुणाध्यक्षाय नमः। ॐ स्थूलसूक्ष्मादिकारणाय नमः। ॐ अप्रकाशाय नमः। ॐ प्रकाशात्मने नमः। ॐ गणाय नमः। ॐ गगनभूषणाय नमः। ॐ विधिस्तुत्याय नमः। ॐ विशालाक्षाय नमः। ॐ विद्वज्जनमनोहराय नमः। ॐ चारुशीलाय नमः। ॐ स्वप्रकाशाय नमः। ॐ चपलाय नमः। ॐ जितेन्द्रियाय नमः। ॐ उदङ्मुखाय नमः। ॐ मखासक्ताय नमः। ॐ मगधाधिपतये नमः। ॐ हरये नमः। ॐ सौम्यवत्सरसञ्जाताय नमः। ॐ सोमप्रियकराय नमः। ॐ महते नमः। ॐ सिंहादिरूढाय नमः। ॐ सर्वज्ञाय नमः। ॐ शिखवर्णाय नमः। ॐ शिवङ्कराय नमः। ॐ पीताम्बराय नमः। ॐ पीतवपुषे नमः। ॐ पीतच्छत्रध्वजाङ्किताय नमः। ॐ खड्गचर्मधराय नमः। ॐ कार्यकर्त्रे नमः। ॐ कलुषहारकाय नमः। ॐ आत्रेयगोत्रजाय नमः। ॐ अत्यन्तविनयाय नमः। ॐ विश्वपवनाय नमः। ॐ चाम्पेयपुष्पसङ्काशाय नमः। ॐ चारणाय नमः। ॐ चारुभूषणाय नमः। ॐ वीतरागाय नमः। ॐ वीतभयाय नमः। ॐ विशुद्धकनकप्रभाय नमः। ॐ बन्धुप्रियाय नमः। ॐ बन्धुयुक्ताय नमः। ॐ वनमण्डलसंश्रिताय नमः। ॐ अर्केशाननिवासस्थाय नमः। ॐ तर्कशास्त्रविशारदाय नमः। ॐ प्रशान्ताय नमः। ॐ प्रीतिसंयुक्ताय नमः। ॐ प्रियकृते नमः। ॐ प्रियभूषणाय नमः। ॐ मेधाविने नमः। ॐ माधवसक्ताय नमः। ॐ मिथुनाधिपतये नमः। ॐ सुधिये नमः। ॐ कन्याराशिप्रियाय नमः। ॐ कामप्रदाय नमः। ॐ गणपलाश्रयाय नमः। इति बुध अष्टोत्तरशतनामावली सम्पूर्णम्। बुधकवचम्। अथ बुधकवचम्। बुधस्तु पुस्तकधरः कुङ्कुमस्य समद्युतिः पीताम्बरधरः पातु पीतमाल्यानुलेपनः कटिं च पातु मे सौम्य शिरोदेशं बुधस्तथा नेत्रे ज्ञानमयः पातु श्रोत्रे पातु निशाप्रियः घ्राणं गन्धप्रियः पातु जिह्वां विद्याप्रदो मम कण्ठं पातु विदोः पुत्रो भुजौ पुस्तकभूषणः वक्षः पातु वराङ्गश्च हृदयं रोहिणीसुतः नाभिं पातु सुराराध्यो मध्यं पातु खगेश्वरः जानुनीरौहिनेयश्च पातु जङ्घे किलप्रदः पादौ मे बोधनः पातु पातु सौम्योऽखिलं वपुः। एतद्दिकवचं दिव्यं सर्वपापप्रणाशनं सर्वरोगप्रशमनं सर्वदुःखनिवारणम् आयुरारोग्यशुभदं पुत्रपौत्रप्रवर्धनं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत्। इति श्रीब्रह्मवैवर्तपुराणे श्रीबुधकवचं सम्पूर्णं। श्रीगुरुभ्यो नमः। हरिः ओम्।